ईशत्वनामकलुषाः कतिवा न सन्ति। ईशत्वनामकलुषाः कतिवा न सन्ति। ब्रह्मादयः प्रतिभवं प्रलयाभिभूताः। ब्रह्मादयः प्रतिभवं प्रलयाभिभूताः। एकः स एव जननि स्थिरसिद्धिरास्ते। एकः स एव जननि स्थिरसिद्धिरास्ते। यः पादयोस्तव सकृत् प्रणतिं करोति। यः पादयोस्तव सकृत् प्रणतिं करोति। ईशत्वनामकलुषाः कतिवा न सन्ति। ब्रह्मादयः प्रतिभवं प्रलयाभिभूताः। ईशत्वनामकलुषाः कतिवा न सन्ति। ब्रह्मादयः प्रतिभवं प्रलयाभिभूताः। एकः स एव जननि स्थिरसिद्धिरास्ते। यः पादयोस्तव सकृत् प्रणतिं करोति। एकः स एव जननि स्थिरसिद्धिरास्ते। यः पादयोस्तव सकृत् प्रणतिं करोति। ईशत्वनामकलुषाः कतिवा न सन्ति। ब्रह्मादयः प्रतिभवं प्रलयाभिभूताः। एकः स एव जननि स्थिरसिद्धिरास्ते। यः पादयोस्तव सकृत् प्रणतिं करोति। लब्ध्वा सकृत् त्रिपुरसुन्दरितावकीनम्। लब्ध्वा सकृत् त्रिपुरसुन्दरितावकीनम्। कारुण्यकन्दलितकान्तिभरं कटाक्षम्। कारुण्यकन्दलितकान्तिभरं कटाक्षम्। कन्दर्पकोटिसुभगास्त्वयि भक्तिभाजः। कन्दर्पकोटिसुभगास्त्वयि भक्तिभाजः। सम्मोहयन्ति तरुणीर्भुवनत्रयेऽपि। सम्मोहयन्ति तरुणीर्भुवनत्रयेऽपि। लब्ध्वा सकृत् त्रिपुरसुन्दरितावकीनम्। कारुण्यकन्दलितकान्तिभरं कटाक्षम्। लब्ध्वा सकृत् त्रिपुरसुन्दरितावकीनम्। कारुण्यकन्दलितकान्तिभरं कटाक्षम्। कन्दर्पकोटिसुभगास्त्वयि भक्तिभाजः। सम्मोहयन्ति तरुणीर्भुवनत्रयेऽपि। कन्दर्पकोटिसुभगास्त्वयि भक्तिभाजः। सम्मोहयन्ति तरुणीर्भुवनत्रयेऽपि। लब्ध्वा सकृत् त्रिपुरसुन्दरितावकीनम्। कारुण्यकन्दलितकान्तिभरं कटाक्षम्। कन्दर्पकोटिसुभगास्त्वयि भक्तिभाजः। सम्मोहयन्ति तरुणीर्भुवनत्रयेऽपि।